अस्माकं इदानीं लघुशब्देन्दुशेखरस्य कारकप्रकरणस्य प्रातिपदिकात् लिङ्गपरिमाणवचनमात्रे प्रथमा अस्य सूत्रस्य विवरणं सिद्धान्तकौमुदी ग्रन्थरीत्या आचार्येण श्रीमता नागोजी भट्टेन व्याख्यानं विवरणं च कृतं। मूलग्रन्थस्य का आशयः सर्वोऽपि आशया यथामति आचार्येण अत्र प्रतिपादिता। इदानीं स्वमतं लिखति स्वसिद्धान्तं वक्तुम् उपक्रमते आचार्य नागेशः। परे त्वत्र सूत्रे प्रातिपदिकार्थशब्देन प्रवृत्तिनिमित्तं तदाश्रयस्य। अत्र किञ्चित् ब्रूमः। नियतोपस्थितिकः प्रातिपदिकार्थः अयं पक्षः अस्माकं भट्टोजीदीक्षितेन वैयाकरणसिद्धान्तकौमुदी ग्रन्थे अस्य सूत्रस्य विवरणप्रसङ्गे प्रातिपदिकार्थपदेन नियतोपस्थितिकः प्रातिपदिकार्थः अयम् अर्थः प्रातिपदिकार्थ एतस्य पदस्य कृतः। तथा च ततः प्राग्वर्तिनां प्राचीनानां काशिकाग्रन्थे वा सुप्रियाकौमुदी ग्रन्थे तत्र प्रातिपदिकार्थशब्दस्य अर्थः सत्ता अर्थः तैः प्रतिपादितः। अत्र इदानीं आचार्य नागोजी भट्टः तत्र प्रवृत्ति निमित्तदाश्रयस्य इति प्रातिपदिकार्थशब्देन अयम् अर्थः ग्राह्यः, नियतोपस्थितिकः न ग्राह्यः। यः प्राचीनैः काशिकाकारादिभिः यो हि अर्थः प्रातिपदिकार्थशब्दस्य कृतः तस्य तद सा अर्थः मया यत् प्रतिपाद्यते तस्य अर्थस्य सः अर्थः उपलक्षणभूतः वर्तते इति रीत्या अत्रैव सत्ता इति कस्य उपलक्षणं कथयति प्रवृत्तिनिमित्ततदाश्रयस्य इति कृत्वा प्राचीनानां यः पक्षः तस्य पक्षस्य स्वपक्षे अंतर्भाव्यं कृत्वा विवरणं करोति। अतः अत्र परे तु अत्र सूत्रे इति अस्माकं परपदेन पूर्वापेक्षया परभिन्ना भवति। प्रायः आचार्य नागोजी भट्ट महोदयानाम् अयं व्यवहारः आत्मानं स्वकीये ग्रन्थे परेतु इति पदेनैव उपस्थापयति। अतएव परिभाषेन्दुशेखरे यथोद्देशं कारकालसंज्ञा परिभाषम् इत्यस्मिन् ग्रन्थे केचित्तु इति यः पक्षागतः तत्र सा पक्षः कस्य नागेशस्य वा अपरस्य वा इति महान् तत्र विवादः वर्तते। यतो हि केचित्तु इति कृत्वा अपरं बोधयति इति एकः कल्पः, एकः कल्पः केचित् इति कथनेन आत्मानमपि उपस्थापयति इति
तत्र द्वौ पक्षौ भवतः। इदानीं तस्य या व्याख्यानशैली वर्तते तदानुसारेण परे तु एतस्य व्याख्यानं तत्र तत्र टीकादिग्रन्थेषु कृतं वर्तते। स्वमतम् आह इति रीत्या व्याख्यानं विवरणं च उपलभ्यते। अतः परे तु इति वर्तते। परे इति पदेन आत्मानम् उपस्थापयति नागोजी भट्टः। परे तु इत्युक्ते नागेशमते तु अत्र सूत्रे अत्र पदं देयम्, अर्थात अस्मिन् सूत्रे प्रातिपदिकात् लिंग परिमाण वचन मात्रे प्रथमा इत्यस्मिन् सूत्रे प्रातिपदिकार्थ शब्देन कः अर्थः लिंग वचनादि ग्रहण सामर्थ्यात् प्रातिपदिकार्थ शब्देन प्रवृत्ति निमित्तं तदाश्रयश्च अर्थः अर्थौ ग्राह्यौ इति अस्मान् बोधयति। अत्र चिन्तनीयं वर्तते प्रवृत्ति निमित्तं तदाश्रयः एवं रीत्या अत्र यः अर्थः कृतः। प्रवृत्ति पदेन का अर्थग्राह्यः, निमित्त पदेन को अर्थग्राह्य। प्रवृत्तेः निमित्तं प्रवृत्ति निमित्तं, प्रवृत्ति पदेन व्यवहारो वा प्रवृत्ति निमित्त भूता शक्ति वा शक्यता अवच्छेदकं वा अथवा पारिभाषिकं यद् वर्तते अस्माकं प्रवृत्ति निमित्त पदेन सुअर्थः अत्र ग्राह्यः। तत्र प्रवृत्ति निमित्त तदाश्रयः एतस्य न्यायकोशकारः कश्चन कोशे बहूनां तत्र संग्रह तस्मिन् कोशे तेन प्रवृत्ति निमित्त पदार्थाः कैः कैः आचार्यैः कथं निरूपिताः तत्र प्रवृत्ति निमित्तम् इति प्रतीकमादाय तैः लिखिताः। पूर्वं सामान्यतया यथा श्रुतो यः अर्थः प्रातिपदिकार्थ शब्देन प्रवृत्ति निमित्त तदाश्रयः ग्राह्यः। अत्र किमस्ति, यतो हि अस्मिन् सूत्रे यदि अस्माकं लिंगग्रहणं भविष्यति तर्हि लिंगग्रहणं यद्यपि अस्माकं लिंगमपि प्रातिपदिकार्थः स्वयमेव अग्रे निरूपयिष्यति। कथमस्ति तत्र सर्वं वयं ब्रूमः क्रमशः। प्रातिपदिकार्थः शब्दस्य सामान्यार्थः प्रातिपदिकजन्य प्रतीति विषयी भूतो अर्थः। अर्थात यस्य प्रातिपदिक संज्ञा भवति तादृश प्रातिपदिक संज्ञक पदवतः जन्यः यः अर्थः प्रतीतिः या जन्यः तादृश प्रतीति विषयी भूतो यो अर्थः सः प्रातिपदिकार्थः। यथा प्रातिपदिक संज्ञकं पदं घटिति पदं घटम् इति वर्तते, तथा च प्रातिपदिक संज्ञा पदवत् घटात् जन्याया घट घटत्व पुंस्त्व पुंस्तत्व समवाय एतेषाम् अर्थानां या उपस्थिति तादृश उपस्थिति विषयी भूताः एते अस्माकम् अर्थाः भवन्ति। प्रातिपदिकजन्यः प्रातिपदिकार्थः अर्थपदेन अत्र बोधाग्राह्यः। न हि घटपदात्
कम्बुग्रीवादिमान् जन्यते। कम्बुग्रीवादिमान् या घटार्थः तत्तु कपालद्वारा, कपाल परिणामः वर्तते, कपालाद् वा जन्यो वर्तते, शब्दात् न जन्यः। शब्दात् तु कपाल विषयकः या वर्तते अस्माकं बोधः शक्ति ज्ञान सहकृत द्वारा तत्र सः बोधा जन्यते। अतएव अत्र प्रातिपदिकार्थ इत्यत्र अर्थपदेन बोध विषयः ग्राह्यः भवति। प्रातिपदिकेन प्रातिपदिकार्थः घटः जन्यते इति तु बाधितं वर्तते। अतः प्रातिपदिकपदेन प्रातिपदिकानां प्रातिपदिक संज्ञक शब्देन किं बोध्यते? अर्थः बोध्यते। प्रातिपदिक श्रूयमाणे तदवाच्य अर्थस्य अस्माकं अंतःकरणे उपस्थिति भवति। वैयाकरण निकाये अंतःकरणे अंतःकरण परिणामो वा वृत्तिः इतरेषां नैयायिकादीनां मते आत्मनुपस्थिति भवति। अत्र प्रातिपदिकार्थ अतः प्रातिपदिकार्थ इत्यत्र या अर्थशब्दः सः बोधं बोधयति। तदुत्तरजाघः प्रत्यर्थः विषयत्वं बोधयति। इदानीं प्रातिपदिकारशब्देन प्रातिपदिकजन्य बोध विषयी भूतो जो अर्थः तादृश प्रातिपदिकारशब्देन स अर्थः यदि ग्राह्यः तदानीं लिंगग्रहणम् अनर्थकं स्यात् इति कृत्वा प्रातिपदिकार्थशब्देन कार्थग्राह्यः तदास्माकम् आचार्यः लिंगग्रहणसामर्थ्यात् बोधयति। आचार्य नागेशः निरूपयति। अस्मिन् सूत्रे प्रातिपदिकार्थशब्देन प्रवृत्तिनिमित्तं तदाश्रयस्य ग्राह्यः। प्रवृत्तिनिमित्तं किं? प्रवृत्तेः निमित्तं प्रवृत्तिनिमित्तं निमित्तन्नाम कारणं घटः घटपदवाच्यः कुतः तत्र किं कारणं को हेतुः? पटः पटपदवाच्यः कुतः तत्र को हेतुः? इत्याशंकायां प्रवृत्ति निमित्त शब्दस्य कोशकारेण एवं उल्लेखः क्रियते। पदशक्यतावच्छेदकं प्रवृत्ति निमित्तम् इति एकः कल्पः। पदशक्यतावच्छेदकं यथास्माकं घट इति पदं तत्सक्यं घटार्थः शक्यता घटार्थे शक्यतावच्छेदकं घटत्वम्। अतः घटत्वं प्रवृत्तिनिमित्तं तस्य घट इत्याकारक व्यवहारस्य किं वर्तते अस्माकं प्रवृत्तिनिमित्तं? तर्हि घटपदशक्यतावच्छेदकं यद् वर्तते तदेव प्रवृत्तिनिमित्तम्। एतावता घटपदस्य शक्यतावच्छेदकं घटत्वम्, अतः प्रवृत्तिनिमित्तकं घटत्वं, तदाश्रयः घटः। अयमेव अस्माकम् इमौ प्रातिपदिकार्थौ नः एताभ्याम् अतिरिक्तः अत्र प्रातिपदिकार्थपदेन प्रातिपदिकार्थः ग्राह्यः लिंगग्रहणसां चिन्तनीयः। तथा च शुक्लपदस्य प्रवृत्तिनिमित्तं शुक्लत्वं, पाचकपदस्य प्रवृत्तिनिमित्तकं पाचकत्वं नाम पाकः, देवदत्तस्य प्रवृत्तिनिमित्तकं तत्तद् चतुष्टयी शब्दानां प्रवृत्तिः पक्षे तत्तद् यः वर्तते अस्माकं देवदत्तादि पदादि पिण्डादिकं प्रवृत्तिनिमित्तम् इति भवति। अपरः प्रवृत्तिनिमित्तशब्दस्य आचार्याः व्युत्पत्तिं लिखन्ति। प्रवृत्तिनिमित्तशब्दार्थः कः
तदानीं वदन्ति प्रवृत्तेः शब्दानाम् अर्थबोधन शक्तेः। प्रवृत्तिपदेन शब्दानां या अर्थबोधन शक्ति वर्तते तस्याः ग्रहणं कर्तव्यम्। प्रवृत्तेः शब्दानाम् अर्थबोधन शक्तेः निमित्तं प्रयोजकं तदेव अस्माकं प्रवृत्ति निमित्तं तच्च शक्यतावच्छेदकं भवति इति आचार्याः वदन्ति। एतावता पदशक्यतावच्छेदकं प्रवृत्ति निमित्तं तदाश्रयः यः अर्थः स अस्माकं प्रातिपदिकार्थः। यथा पटपदस्य शक्यार्थः पटः, शक्यता पटे, शक्यतावच्छेदकं पटत्वम्, अतः पटत्वमेव अस्माकं घट इति शब्दव्यवहारस्य निमित्तभूतं वर्तते। एवञ्च अस्माकं शक्यतावच्छेदकमेव प्रवृत्तिनिमित्तकम्। तदाश्रयः घटत्वं प्रवृत्तिनिमित्तं, तदाश्रया घटः। अत्र इदानीं घटघटत्व इत्यस्माकं प्रातिपदिकार्थः। तस्मिन् घटे पृथिवीत्वं वा द्रव्यत्वं वा पदार्थत्वं वा पुंस्त्वं वा इति घटपदस्य घटव्यवहारस्य प्रवृत्तिनिमित्तभूताः न भवन्ति। अर्थात यह असाधारण धर्म स एव अस्माकं प्रवृत्तिनिमित्तपदेन ग्राह्यः। घटे नाना धर्माः सन्ति, ते नास्माकं प्रवृत्तिनिमित्तपदवाच्याः। अतः कथयन्ति पदशक्यतावच्छेदकं प्रवृत्तिनिमित्तं। तथा च शक्तिवाद ग्रंथे किं वर्तते? वाच्यत्वे सति वाचवृत्तित्वे सति वाचोपस्थितीय प्रकारत्वम् उद्वा प्रकारताश्रयत्वम् इति कृत्वा अस्य प्रवृत्तिनिमित्त शब्दस्य अयं पारिभाषिकः अर्थः, परिभाषितो अर्थः उच्यते। तत्रैव अपरः कल्पः एकः उद्भावितः कुसे निरवच्छिन्न विशेषतानुरूपित प्रकारतावत् इति प्रवृत्तिनिमित्तम् इति शाब्दिकाः वदन्ति इति तत्र तत्र एवं रीत्या शाब्दिकानां प्रवृत्तिनिमित्त पदार्थकः आचार्येण उक्तः निरवच्छिन्न यास्माकं विशेष्यतानुरूपित प्रकारतावत् सः अर्थः शाब्दिकानां वर्तते प्रवृत्तिनिमित्तभूतः इति पंक्ति तत्रत्यः निरवच्छिन्न विशेष्यतानुरूपित प्रकारतावत् इति शाब्दिकाः वदन्ति इति। तस्मात् प्रवृत्तिनिमित्त पृथक पृथक उतवा आर्थिकम् आलोडनं कृत्वा एकमेव वा इति सर्वम् अस्माभिः चिन्तनीयम्। अत्र यदा अस्माकं निर्वच्छिन्न विशेष्यतानुरूपित प्रकारतावत् वर्तते प्रवृत्तिनिमित्तं, तदाश्रयः प्रातिपदिकार्थः। तदानीं घटः इत्यत्र निर्वच्छिन्न विशेष्यता घटे तद्विशेष्यतानुरूपित प्रकारतावत् वर्तते अस्माकं घटत्वं प्रवृत्तिनिमित्तम् इति। तस्य आश्रयः घटः इति कृत्वा प्रवृत्तिनिमित्त तदाश्रयत्वात् किं भवति? अस्माकं घटस्य तत्र घटघटत्वस्य प्रातिपदिकार्थपदेन ग्रहणं भवति, पुंस्त्वादीनां प्रातिपदिकार्थेन ग्रहणं न भवति। तत्र घटघटत्वातिरिक्तः वर्तते तत्र अस्माकं पुंस्त्वादिकं प्रातिपदिकार्थेन तत्र प्रथमा न सिद्धा, तत्र लिंगग्रहणेन तत्र प्रथमा कार्या। एवं
तत्र कृष्णा श्री ज्ञानम इत्यत्रापि यद्भट्टो दीक्षितेन एते दृष्टान्ताः प्रातिपदिकार्थस्य उदाहरणरूपेण उदाहृताः ते अपि लिङ्गग्रहणस्यैव उदाहरणानि एतेषां मते तथा च लिङ्गाधिकस्य एतत् सर्वम् उदाहरणं बोध्यम् अत्र सूत्रे प्रातिपदिकार्थशब्देन प्रवृत्तिनिमित्तदाश्रयः एतावतरा इतरस्मिन् सूत्रे प्रातिपदिकार्थपदेन सर्वोऽपि अर्थः ग्राह्यः। तत्र तेन किं भवति लिङ्गस्यापि तत्र ग्रहणं यथा ह्रस्वो नपुंसके प्रातिपदिक इत्यत्र प्रातिपदिकपदेन सर्वोऽपि अर्थः लिङ्गरूप अर्थोऽपि तत्र ग्राह्यः। तेन समोर्नपुंसकात् इत्यादौ लोपादिकं सम्पन्नं भवति। अतः अत्र विशेषतः अत्र सूत्रे इति अत्र पदं योजयति भ्रमः न स्यात्। सूत्रे इति उच्यमाने कस्यचित् मनसि स्यात् सूत्रत्वावच्छेदकावच्छेदेन यस्मिन् यस्मिन् सूत्रे प्रातिपदिकपदस्य प्रयोगः तादृश प्रातिपदिकपदेन प्रातिपदिकजन्य यः अर्थः स सर्वोऽपि अर्थः प्रवृत्तिनिमित्तदाश्रयरूपेण एव ग्राह्यः इति भ्रमः स्यात्। अतः अत्र इति पदं योज्यते। अत्र नाम अस्मिन् सूत्रे इति अतएव स्पष्टतया भ्रम भंगाय सूत्रे प्रातिपदिकार शब्देन इति उच्यमाने भ्रमः स्यात्। अस्मिन् व्याकरणे यस्मिन् यस्मिन् सूत्रे प्रातिपदिकं पदम् आगच्छति तादृश प्रातिपदिक पदेन सर्वोऽपि प्रवृत्तिनिमित्तदाश्रयरूपः अर्थः ग्राह्यः इति भ्रमः भवेत्। तन्नाशाय स्पष्टतया बोधनाय कथयति अत्र सूत्रे एवं उच्यमाने आगच्छति अस्मिन् सूत्रे अस्माकम् आचार्यस्य प्रवृत्तिनिमित्त तदाश्रयरूपेण यः अर्थः सग्राह्यः। अन्यत्र ह्रस्वो नपुंसके प्रातिपदिक इत्यत्र प्रातिपदिकार्थवाचकात् प्रातिपदिकात् सुआदिकं यत् आगतं तस्य यः लोपः भवति तत्र लिङ्गस्यापि ग्रहणं भवति तत्र चिन्ता नास्ति। अतः अत्र प्रातिपदिकार्थपदेन कः अर्थः ग्राह्यः तदानीं प्रवृत्तिनिमित्त तदाश्रयः इति गृहीतः। इदानीं प्रवृत्तिनिमित्त तदाश्रयः प्रवृत्तिनिमित्त शब्दस्य पृथक् पृथक् आचार्यैः तत्र तत्र विवरणं कृतम्। इदानीं तद्विवरणम् अहम् उपस्थापयामि। अस्माकम् आचार्याः लिखन्ति वाच्यत्वे सति वाच्यवृत्तित्वे सति वाच्योपस्थिति प्रकारत्वम् उदित प्रकारताश्रयत्वं चिन्ता नास्ति। अत्र एतस्य पदकृत्यम् अस्माभिः प्रस्तूयते। तत्र अस्मिन् प्रवृत्तिनिमित्तस्य इदं लक्षणं प्रवृत्तिनिमित्तपदेन किङ्कार्थग्राह्यः शक्यतावच्छेदकः यः अर्थः सः प्रवृत्तिनिमित्तपदेन ग्राह्यम् सः अर्थः ग्राह्यः प्रवृत्तिनिमित्त। तत्र तस्मिन् पदशक्यतावच्छेदकरूपे प्रवृत्तिनिमित्ते एतद् लक्षणं गच्छेत। तदानीं तु साधु इदानीम् अस्माकं प्रवृत्तिनिमित्तस्य यद् लक्षणं किं वर्तते वाच्यत्वे सति वाच्यत्वे सति वाचवृत्तित्वे सति वाच्योपस्थिति प्रकारता वत्वं प्रकारत्वं प्रकारताश्रयत्वम् इति भिन्न भिन्न रूपेण तत्र तत्र उल्लेखः उपलभ्यते। इदानीं वाच्यत्वे सति वाचवृत्तित्वे सति वाच्योपस्थिति प्रकारत्वम् इति उच्यमाने घटत्व इत्यत्र समन्वयः अस्माभिः आदौ क्रियते। यतो हि जात्याकृत व्यक्तयः पदार्थः इति
तार्किकाणां सिद्धान्तः। इदानीम् अस्माकम् उभयम् इति भाष्यकारेण पस्पसाह्निके उक्तं तदरीत्या वाच्यत्वे सति वाचवृत्तित्वे सति वाच्योपस्थितिः प्रकारताश्रयत्वं घटपदवाच्यः घटः घटत्वञ्च तत्र घटत्वं घटे तिष्ठति तथा च घटत्वं घटपदवाच्यमपि भवति। घटः इत्याकारकज्ञानं वर्तते तस्मिन् ज्ञाने घटः विशेषतया भासते तत्र घटत्वं प्रकारतया भासते। एतावता वाच्योपस्थितीय प्रकारत्वं कुत्र गतं प्रकारः घटत्वं प्रकारत्वं घटत्वे। एतावता घटपदस्य प्रवृत्तिनिमित्तं घटत्वं कुतः प्रवृत्तिनिमित्त लक्षणेन आक्रान्तत्वात्। इदमेव अस्माकं लक्षणस्य लक्ष्यं वर्तते। अतः वाच्यत्वे सति वाचवृत्तित्वे सति वाच्योपस्थिति प्रकारता त्वम् इति कृत्वा तत्र प्रकारत्वं लक्षणं संगच्छते। अतः घटपदस्य प्रवृत्तिनिमित्तं घटत्वं भवति। पुनश्च अस्मिन् यदि वाच्यत्वे सति एतत् अपहाय किन्देयम् अस्माकम् एतावत् वक्तव्यं तदानीं कथयति वाच्यवृत्तित्वे सति वाच्योपस्थितीय प्रकारताश्रयत्वम् इति एते वदन्ति। तदानीम् अस्माकम् आकाशः शब्दाश्रयत्वम् आकाशस्य लक्षणम् एतत् कथन वदति। तत्र आकाशपदार्थः कः आकाशः शब्दाश्रयः इति आकाशः शब्दाश्रयः इति उच्यमाने अत्र आकाशस्य प्रवृत्तिनिमित्तम् आकाशत्वं तदाश्रय आकाशः तत्प्रकारीभूतः पदार्थ आकाशत्वं भवति। इदानीं कथयति सा प्रयोगदर्शनात् आकाशपद अप्रवृत्तिनिमित्ते यतो हि पर्यायवाची शब्दानां कोशातस्थले सह प्रयोगो न भवति इति कृत्वा शब्दाश्रयः आकाशः इति उच्यमाने किमस्माकं समायाति। इदानीं वाच्यत्वे सति न दीयते तर्हि आकाशपदवाच्यः आकाशः तस्मिन् आकाशपदजन्यः या वर्तते तस्मिन् आकाशपदजन्य उपस्थितौ प्रकारतावद् वर्तते अस्माकं शब्दाश्रयत्वम्। तच्च शब्दाश्रयत्वं कुत वर्तते आकाशे वर्तते इति कृत्वा कथयन्ति शब्दाश्रयत्वमपि आकाश शब्दस्य प्रवृत्तिनिमित्तम् इदानीं वाच्यत्वे सति इति प्रथमदलं न दीयते तत्र अतिप्रसक्तिः सम्पन्ना। ताम् अतिप्रसक्तिं निवारयितुं वाच्यत्वम् इति अस्मिन् लक्षणे देयम्। तथा सति नास्ति तत्र दोषः। न हि आकाशपदवाच्यः शब्दाश्रयः उभयोः पर्यायवाचित्वेन अतः आकाशपदवाच्यत्वं शब्दाश्रयत्वे नास्ति। तत्र वाच्यवृत्तित्वेपि वाच्योपस्थिति प्रकारताश्रयत्वेपि विशेषणाभावप्रयुक्त विशिष्टस्य अभावागच्छति। अलक्ष्ये लक्षणस्य गमनम् इदानीं न जातम् अतः नास्ति अतिव्याप्ति। शब्दाश्रयत्वे अतिव्याप्ति दोष परिहाराय तत्र वाच्यत्वे सति प्रथमं दलं देयम्।
तर्हि एतावदेव उच्यमाने वाच्य वृत्तित्वम् इत्युक्त्या कथं तत्र कथयति एतावद् वक्तव्यं वाच्यत्वे सति वाच्य वृत्तित्वे सति एतावद् वक्तव्यं वाच्योपस्थिति प्रकारताश्रयत्वं किमर्थं दीयते दलद्वयं देयम् वाच्यत्वे सति इति उच्यमाने संयोगेऽपि अतिव्याप्ति अतः यतो यस्माकं जात्याकृतव्यक्तयः पदार्थः इति पक्षे वाच्यमात्रम् उच्यमाने घटः अपि घटस्य प्रथम मात्रं वाच्यत्वं प्रवृत्तिनिमित्तं तर्हि वाच्यत्वं घटेऽपि घटस्य प्रवृत्तिनिमित्तं घटः अपि स्यात् अतः तद्वारणाय वाच्यवृत्तित्वं देयम् तदानीं वाच्यवृत्तित्वं दीयते चेत् तदानीं तत्र दोषः गतः आका शब्दाश्रयत्वे एतावता किं देयं वाच्यत्वं देयं वाच्यवृत्तित्वम् एतावदेव दीयते अर्थात् इदानीं वाच्यत्वे सति वाच्यवृत्तित्वे सति एतावत् उच्यमाने तत्र नातिव्याप्ति शब्दाश्रयत्वे घटे नातिव्याप्ति इति अस्माकम् आगच्छति तथापि किं वाच्योपस्थिति प्रकारताश्रयत्वं किमर्थं तदानीं कथयन्ति एवं उच्यमाने जात्याकृत व्यक्तयः पदार्था एवं उच्यमाने तत्र अस्माकं वाच्यता वर्तते तत्र अवयव संयोग विशेषे इति वदन्ति इति कृत्वा वाच्यत्वं तत्र गतम् अतः किं देयं वाच्यवृत्तित्व इति युक्त्या तदानीं वाच्यत्वे सति वाच्यवृत्तित्वं तर्हि अस्माकं या वर्तते वाच्यवृत्तित्वं नास्ति इति कृत्वा तत्र अपि यदि इदानीं वाच्यवृत्तिरपि यदि अवयवसंयोगः यतोहि तदानीं किं करणीयं वाच्योपस्थिति प्रकारताश्रयत्वं तत्र नास्ति अतः तद्दोषपरिहाराय किं देयम् अस्माकं वाच्यत्वे सति एवञ्च वाच्यवृत्तित्वे तत्र गतं वाच्योपस्थिति प्रकारताश्रयत्वं तत्र आगच्छति तदानीं कथयति इदानीं यथा एवं रीत्या वाच्यत्वे सति वाच्यवृत्तित्वे सति वाच्योपस्थिति प्रकारताश्रयत्वम् अत्र देयं भवति अपरः एवं अस्माकं पक्षधरमिश्रः अस्य लक्षणस्य समन्वयम् एवं करोति वाच्यत्वे सति वाच्यवृत्तित्वे सति वाच्योपस्थिति प्रकारताश्रयत्वं तेन एवं लक्षणस्य स्वरूपं गदितं तदनन्तरं कथयति तथैव अत्र यदि तत्र प्रथमं दलं न दीयते वाच्यत्वे सति तर्हि शब्दाश्रयत्वे अतिव्याप्तिः तत्परिहाराय अत्र वाच्यत्वे सति देयं तथा सति नास्ति दोषः अपरः कल्पः तेन तथैव यथा मया प्रतिपादिता जात्याकृतव्यक्तयः पदार्थः इत्यस्मिन् पक्षे घटपदवाच्यः यवदितस्माकम् अवयवसंयोगविशेषरूपाय आकृति तस्याम् आकृतौ अतिव्याप्तिः जातः अतः द्वितीय यद्दलं तद्देयं कथयति वाच्यत्वे सति वाच्यवृत्तित्वे सति वाच्योपस्थितीय प्रकारताश्रयत्वम् इति सप्तन्तं द्वितीयदलं तेन निवेशितम् अर्थात् वाच्यत्वे सति एतावद्देयं वाच्योपस्थिति प्रकारताश्रयत्वं तत्रापि संगच्छति तत्परिहाराय वाच्यवृत्तित्वं देयं तदानीं कथयति एवम् उच्यमाने अस्माकं किमस्ति इदानीं द्वितीयं दलं तत्र अतिव्याप्ति निराशाय अवयव संयोग आकृतो अतिव्याप्ति निराशाय वाच्यत्वे सति वाच्यवृत्तित्वे सति इति दत्तं वर्तते वाच्य एव तस्मिन् अवयवे तिष्ठति वाच्ये अवयवः न तिष्ठति नियमः एतेषाम् अवयवः अवयवेषु तिष्ठति अवयवः अवयवीषु न
शाखासु वृक्षः तदवत अतः अत्र वाच्य वृत्तित्वं नास्ति। गोपद वाच्यः यासमाकं न अवयवः इति कृत्वा वाच्यत्वे सति वाच्यत्वमस्ति अवयव संयोगे, परन्तु वाच्यवृत्तित्वं नास्ति इति कृत्वा कथयति अवयव संयोगस्तु अवयवे तिष्ठति अवयविषु न तिष्ठति इति कृत्वा वाच्यत्वे सति वाच्यवृत्तित्वं तत्र न गतम्। तदानीं कथयति द्वयमेव देयं तृतीयं किमर्थं? तदानीं कथयति मृतपदवाच्यः किमर्थते अस्माकं मृतपदवाच्या अस्माकं घटः तस्मिन् मृतपदवाच्यः कपालः मृतपदवाच्ये कपाले मृतपदवाच्या घटः तिष्ठति। एतावत् वाच्यत्वे सति वाचवृत्तित्वं कुत्र गतं? घटे गतं। नहीं मृत चलति एतावतः तत्र गतम्। अतः किं करणीयम्? तद्दोष परिहाराय वाच्योपस्थितीय प्रकारताश्रयं वक्तव्यम्। अतः मृतपदवाच्ये कपाले मृतपदवाच्या घटः तत्र तिष्ठति, तथापि मृदितुच्यमानेन मृदत्वं प्रकारतया भासते, घटत्वं न प्रकारतया भासते। अतः तत्र घटे मृतपदवाच्यता वाच्ये मृत इत्यस्य प्रवृत्तिनिमित्तं घटः स्यात्। तत्परिहाराय अतिव्याप्ति दोष परिहाराय तत्र किंदेयं वाच्यत्वे सति वाच्यवृत्तित्वे सति वाच्योपस्थिति प्रकारताश्रयत्वं तत्र घटे नास्ति अपितु मृदत्वे अस्ति। इति कृत्वा अस्माकं तत्र लक्षणं न गतम्। अतः एवं रीत्या अत्र अस्माकं दोषः नास्ति। अतः वाच्यत्वे सति वाच्यवृत्तित्वे सति वाच्योपस्थिति प्रकारताश्रयत्वम् इदं यद् वर्तते लक्षणम् अस्माकं शक्तिवादी ग्रन्थे तद्रीत्या अस्य समन्वयः कोशरीत्या निरवच्छिन्न विशेष्यता निरूपित प्रकारत्वम् इति कृत्वा प्रकारतावत्वम् इति लिखितं शाब्दिकानां मते तदैव प्रवृत्तिनिमित्तकम् अस्माकं घटत्वे गच्छति इति कृत्वा घटत्वम् अस्माकं किं भवति? प्रवृत्तिनिमित्तं भवति, तदाश्रयः घटः भवति, तदातिरिक्तः अत्र अर्थः पुंस्त्वादिकं वर्तते। अतः अत्र प्रातिपदिकार्थेन प्रथमा न अपितु तत्र लिङ्गाधिक्यग्रहणेन प्रथमा तत्र भवति। अतएव लिखति अत्र सूत्रे प्रातिपदिकार्थशब्देन प्रवृत्तिनिमित्तं तदाश्रयस्य ग्रहणम् उभयोः ग्रहणं भवति। इदानीं कथयति प्रवृत्तिनिमित्त तदाश्रयः इति त्वया उक्तः। अर्थात् तस्य सामान्यतयः अर्थः कृतः अस्माकं चन्द्रकलाकारेण प्रवृत्तिनिमित्तं यस्मात् शब्दात् प्रथमाभिधानं तत्तच्छब्द प्रवृत्तिनिमित्तम् इत्यर्थः। यस्मात् अस्माकं प्रथमा शब्दात् विधेया वर्तते यत् यं शब्दम् उद्देश्य तादृश शब्दवृत्तीयः अस्माकम् अर्थः स अर्थः प्रवृत्तिनिमित्त पदेन ग्राह्यः। तथा च तदाश्रय पदेन तदाश्रयः स च तदाश्रयः। इदानीं स च मुख्य इव आरोपित तदाश्रयोऽपि। इदानीम् अस्माकं प्रवृत्तिनिमित्तं यथा आचार्येण द्विविधं प्रवृत्तिनिमित्तम् एकः स्वाभाविकः पदार्थः प्रवृत्तिनिमित्तरूपः, अपरः खलु आरोपितः। तत्र आरोपित पदार्थः कः? तदेव कथयति स च मुख्य इव। यथा अस्माकं
सिंहो माळवकः इत्यत्र मुख्यार्थः का वर्तते अस्माकं सिंह सिंहत्व इति अस्माकं प्रवृत्ति निमित्त तदाश्रय रूपः मुख्यार्थः। तच्च माळवकी नास्ति अस्माकं नये शक्यतावच्छेदक आरोपेव लक्षण उत वा अप्रसिद्धा शक्ति। इदानीम् अस्माकं शक्यः पदार्थः सिंहशब्दस्य सिंहशक्यः शक्यता सिंहार्थे शक्यतावच्छेदकं सिंहत्वं तच्च सिंहत्वं कुत्र आरोप्यते अन्वयानुपत्ति द्वारा माळवकी आरोप्यते। यथा गंगायां घोषः इदानीं शक्यतावच्छेदकं गंगापदस्य गंगात्वं तदेव गंगात्वं तटे आरोप्य जनः एवं गदन्ति गंगायां घोषः। तथैव अत्र प्रवृत्ति निमित्त प्रकारक आरोप विशेष्यः तदाश्रयः एतस्य अर्थः आरोपित तदाश्रयः प्रवृत्ति निमित्त यः प्रकारः तादृश प्रकारस्य यः आश्रयः स तु विशेष्यः भविष्यति। यथा अस्माकं प्रवृत्ति निमित्तं सिंह शब्दस्य प्रवृत्ति निमित्तं सिंहत्वं तस्य कुत्र आरोपः करणीयः माळवकी आरोपः क्रियते तर्हि प्रवृत्ति निमित्त प्रकारक आरोप्य विशेष्यः का भविष्यति अस्माकं माळवकः भविष्यति आरोपित तदाश्रयोपि इति कृत्वा सोऽपि अस्माकं प्रातिपदिकार्थः इति भवति। इदानीम् अत्र यद् उदाहरणं दत्तं किं वर्तते अस्माकं गोपी पुंयोगादाख्यायम् इति कृत्वा गोपी शब्दः निष्पद्यते। अत्र गोपस्य स्त्री गोपी पुंयोगी प्रत्ययो भवति। तच्च गां पाति रक्षतीति गोपाः इति कृत्वा गोपा भवति। तत्र गोपशब्दस्य प्रवृत्ति निमित्तं गोपालन कर्तृत्वं तच्च गोपालन कर्तृत्वं कथयन्त स्वाभाविकोऽयं धर्मः पुरुषस्य। तर्हि गोपालन कर्तृत्वं प्रवृत्ति निमित्तं कस्य गोपपुरुषस्य तस्य गोपालन कर्तृत्व रूप गोपा शब्दस्य प्रवृत्ति निमित्तं तस्य कुत्रारोपः स्त्रीषु आरोपः। तदानीं तत्र पुंयोग इति कृत्वा गीपा प्रत्ययो भवति। अतः अत्र गोपालन कर्तृत्वं वास्तविकं प्रवृत्ति निमित्तं गोप इत्यत्र वर्तते गोपी इत्यत्र अस्माकं किं वर्तते आरोपितं वर्तते प्रवृत्ति निमित्तम्। एतावता गोपालन कर्तृत्व रूप प्रवृत्ति निमित्तवती का जाता गोपी सहापि अस्माकम् इदानीं सोऽपि पदार्थः प्रवृत्ति निमित्त तदाश्रयत्वात् प्रातिपदिकार्थः। अत्र लिंगम् अधिकं वा प्रथमः आगच्छति। एतस्य तात्पर्यमस्ति यतो हि लिंगे किं कर्तव्यमासीत् प्रातिपदिकार्थापेक्षया यत्र लिंगं मात्रम् अधिकं भासते। अत्र पुंयोगत्वं वर्तते पुंयोगाख्यायं कथयति। तच्च पुंयोगत्वं किमस्ति अस्माकं पुंयोगत्वं नात्र प्रवृत्ति निमित्तं पुंयोगत्वं न अस्माकं लिंगान्तर्गतं। तर्हि गोपी तत्र किमस्ति तत्र अधिकं भासते लिंगापेक्षयापि तर्हि किं स्यात् एवम् उच्यमाने कथयति। अत्र गोपत्व प्रकारक आरोप विशेषार्थ बोधकत्वे एते लिखन्ति
तथा च अत्र गोपी इत्यत्र यद् वर्तते गोपालन कर्तृत्वं गोपत्व रूपं तस्य तत्र आरोपः क्रियते। एवं च प्रवृत्ति निमित्त तदाश्रय तदतिरिक्तात्र लिंगम अधिकं भासते लिंगग्रहणेन तत्र प्रथमा आगच्छति। अतः गोपी इत्यादौ स्वादेर प्रकृतेर लाक्षणिकत्वेपि इदानीं या गोपी इति अस्माकं वर्तते सुप्रत्ययस्तया प्रकृतिः तस्य लाक्षणिकत्वेपि अर्थात लाक्षणिकत्वं नाम तत्र गोपत्व प्रकारक आरोप विशेष्यार्थ बोधकत्वेपि इदं गोपित्वं न किं वदति गोपत्व प्रकारक आरोप विशेष अर्थ बोधकत्वेपि बोधजनकत्वेपि तत्र अस्माकं प्रवृत्ति निमित्त रूपं तदाश्रयस्य च तत्र सत्वात् भवति एतदपि अस्माकं प्रादिपदिकार्थपद वाच्यं प्रादिपदिकार्थेन प्रथमात्र नकारे तत्तो लिंगग्रहणेन अत्र केवलं कथि अत्रापि प्रादिपदिक प्रवृत्ति निमित्त तदाश्रय समन्वयकरणाय एवं आचार्येण अत्र गद्यते। तदेव इति सा मुख्य इव आरोपितः अर्थः कृतः। तथा च अत्र मुख्य इव आरोपितः एवं क्रियमाणे अस्माकं तत्र क्रियमाणे तदाश्रयः इति कथितः। इदानीम् अस्माकं किमागतं प्रादिप्रवृत्ति निमित्त तदाश्रयः यः आरोपितः वर्तते तस्यापि ग्रहणं जातम् अतः नास्ति अत्र अव्याप्ति रूपः दोषः। तदेव अत्र कथयति न दोषः अव्याप्ति रूपा दोषः। अतएव गोपी इत्यादौ स्वादेर प्रकृतेर लाक्षणिकत्वेपि न दोषः। इदानीं का अर्थः कृतः प्रादिपदिकार्थपदेन प्रवृत्ति निमित्त तदाश्रयः ग्राह्यः अयम् अर्थः कृतः। एवं क्रियमाणे का भवति अस्माकं प्रवृत्ति तदानीं कथयति अस्मिन् सूत्रे प्रादिपदिकात् लिंग परिमाण वचन मात्रे अस्मिन् सूत्रे किं भवति लिंगग्रहणं सार्थकं सप्रयोजनकम्। यतोहि इदानीं कृष्ण शब्दात् श्रिय शब्दात् ज्ञान शब्दात् प्रथमा प्रादिपदिकार्थेन नागच्छति। तत् प्रथमाकरणाय तटादिषु यथा प्रथमाकरणाय लिंगग्रहणं भट्टोजी दीक्षितस्य मते एतस्य मते कृष्णाश्री ज्ञानम् इत्यत्रापि तत्र प्रथमाकरणाय लिंगग्रहणं सार्थकम्। अतएव इदानीम् अस्माकं प्रवृत्ति निमित्त तदाश्रयस्य ग्रहणादेव किं भवति तदानीम् अस्माकं किमागतं लिंगस्य तदेव कथयति। अतएव लिंगग्रहणम् इदानीम् अस्माकं लिंगग्रहणमपि किं जातं सार्थकं जातं। प्रवृत्ति निमित्त तदाश्रय अन्तर्गतं लिंगं नागच्छति। तदतिरिक्तः अर्थः लिंगग्रहणं लिंगः लिंग पदार्थः अतिरिक्तः संपन्न तत्र प्रथमाकरणाय सूत्रे लिंगग्रहणं कर्तव्यम्। कथयति कथं लिंगस्य प्रादिपदिकार्थत्वम् इति आकांक्षा जाता। लिंगस्य कथं प्रादिपदिकार्थत्वं तदानीं बहु स्पष्टतया इदानीम् अस्माकम् आचार्य लिंगमपि अस्माकं प्रादिपदिकार्थः कुतः प्रादिपदिकार्थः तदानीं पाणिनेः यत् सूत्रं वर्तते तदेव अत्र उदाहरणरूपेण उदाहृतं तेन स्वमोर्नपुंसकात् इदं सूत्रं किं करोति। कथयति नपुंसकात् परयोः स्वमोर्लुक् भवति इदं सूत्रम् एवं वदति। अस्माकं विभक्ति कस्मात् आगच्छति ज्ञाप्रादिपदिकात् इति अधिकारः वर्तते। प्रादिपदिकात् आगच्छति
यदि अस्माकं लिंगम न प्रातिपदिकार्थः तर्हि लिंग तु प्रातिपदिकार्थ अतिरिक्तः वर्तते इति कृत्वा लिंगवाचकात् प्रथमा न अर्थात् या विभक्ति अस्माकम् आगच्छति प्रातिपदिकात् एव आगच्छति। यदि अस्माकं लिंगं प्रातिपदिकार्थः न भवेत् तर्हि लिंगवाचकं प्रातिपदिकं न भविष्यति, तस्मात् प्रथमा न आगच्छति। पुनः प्राप्तौ सत्याम् इति कृत्वा प्रथमा तत्र समोर प्राप्तिरेव नास्ति, तल्लुग्विधानाय समोर नपुंसकाय सूत्रे समोर ग्रहणं किं भविष्यति, व्यर्थमेव भविष्यति, इदं सूत्रमेव व्यर्थम्। तथैव ह्रस्थो नपुंसके प्रातिपदिकस्य इदं कथयति नपुंसके वर्तमानं वाचकता संबंधे नपुंसके वर्तमानस्य प्रातिपदिकस्य ह्रस्वः। एतावता यदा अस्माकं प्रातिपदिकार्थलिङ्गम् अस्त्येव नहि कथं प्रातिपदिकार्थ वाचकता संबंधेन तत्र भवेत्। तस्मात् किमागतम् अस्माकं प्रातिपदिकार्थः लिङ्गमपि वर्तते। तथा च तस्मात् छसो न पुंसि इत्यत्र किं वर्तते, दीर्घीभूतात् पुंसि वर्तमानात् दीर्घीभूतात् प्राक् किम् आगच्छति सतो सस्य न भवति। अत्रापि पुंसि वर्तमानात् इति पुंसिति प्रातिपदिके इति विशेषणम् आगतं, तत्रापि तत्र वाचकता संबंधेन इति कृत्वा कथयन्ति। एतावता प्रातिपदिकस्य अर्थः पुंसो हि वर्तते, प्रातिपदिकस्य अर्थः नपुंसकत्वं वर्तते। स्त्रियामिति भाष्यकारेण द्योत्यो पक्षः उद्भाविकः, तद्वारा स्त्रीत्वमपि प्रातिपदिकार्थः। अतएव कथयति लिंगग्रहणं सार्थकं यदि यत् प्रातिपदिकार्थत्वेन प्रवृत्तनिमित्तदाश्रयस्य न ग्रहणम् अपित प्रातिपदिकार्थपदेन प्रातिपदिकजन्यविषयीभूतो अर्थग्राह्यः तदानीं प्रातिपदिकान्तर्गतं पुंस्वपि आगच्छति, प्रातिपदिकार्थान्तर्गतम् अस्माकं नपुंसकत्वमपि आगच्छति, प्रातिपदिकार्थान्तर्गतत्वम् अस्माकं स्त्रीत्वमपि आगच्छति। एतानि लिङ्गानि भवन्ति। एतावता लिङ्गानामपि यत्र अन्तर्भावः जातः लिङ्गग्रहणम् अनर्थकं स्यात्। अतः यथा लिङ्गग्रहणं सार्थकं भवेत् तदर्थम् अत्र प्रातिपदिकार्थपदेन कश्चन संकुचितः अर्थग्राह्यः सचकः प्रवृत्तनिमित्तदाश्रयश्च अतः अन्यथा समूर्णपुंसकात् इत्यादि शास्त्र प्रामाण्येन आदितः ग्राह्यः तस्मात् छसो नपुंसि रंसो नपुंसके प्रातिपदिकस्य स्त्रियां सूत्रस्य भाष्यम् इत्यादि प्रामाण्येन लिङ्गस्यापि प्रातिपदिकार्थतया प्रातिपदिकार्थ अंतर्गततया प्रातिपदिकार्थतया नाम प्रातिपदिकार्थ वाच्यतया वाच्यत्वात् प्रातिपदिकार्थ अंतर्गततया तद वै अर्थं लिङ्गग्रहणं वै अर्थं स्पष्टमेव। लिङ्गग्रहणं किं स्यात्, व्यर्थं स्यात्। कुतः लिङ्गस्य प्रातिपदिकार्थत्वादेव संग्रहः। लिङ्गस्य प्रातिपदिकार्थत्वे अन्तर्भूतं तथा च लिङ्गग्रहणं किं स्यात्, निरर्थकं स्यात्, निष्प्रयोजनकं स्यात्। तस्मात् लिङ्गग्रहण सार्थक्याय लिङ्गग्रहणस्य सत्प्रयोजनता प्रतिपादनाय अस्मिन् सूत्रे लिङ्गग्रहणेन भगवता पाणिने इदं तात्पर्यं वर्तते। आचार्य नागेशः वदति तत्र प्रातिपदिकार्थपदेन प्रातिपदिकार्थ शक्ति विषयी प्रातिपदिक शक्ति विषयी भूतो अर्थः न गृह्यते अपितु कश्चन विलक्षणः पारिभाषिकः सचार्थकाः इति मनसि निधाय नागेशः भवति प्रवृत्तिनिमित्त तदाश्रयः इति अस्मिन् सूत्रे प्रातिपदिकार्थलिङ्ग परिमाणवचनमात्रे सूत्रे तत्र प्रातिपदिकार्थेन ग्राह्या तेन तत्र लिङ्गग्रहणं सप्रयोजनकं भवति। लिङ्गग्रहणमेव अस्मिन् अर्थे प्रमाणम्। अन्यत्र तत्र तत्र लोपादिविधानसामर्थ्यात् प्रातिपदिकार्थपदेन त्रयः वा तत्र अर्थाग्राह्या पञ्च वा अर्थाग्राह्याः यतो प्रातिपदिकार्था त्रयं वा पञ्च वा इति पक्षाः भवन्ति। अन्यत्र त्रया वा प्रातिपदिकार्थपदेन ग्राह्याः पञ्च वा ग्राह्याः तत्र तथैवस्तु अत्र तु अस्माकं
प्रातिपदिकार शब्देन अस्मिन् सूत्रे अस्माकं प्रवृत्ति निमित्त तदाश्रयः एतादृश कश्चन विलक्षणः पारिभाषिकः प्रातिपदिकार्थ शब्देन अर्थाग्राह्यः तायः पारिभाषिके अर्थे मानम् अस्माकं वर्तते लिंगग्रहणं तेन लिंगग्रहणं सार्थकं भवति तथा च अस्माकं यदा प्रातिपदिकार्थे अंतर्गत एवं एवं रीत्या अतएव कथयति स्त्रियां तु सूत्रे स्त्रीत्वे द्योति इत्यादि भाष्येदास्माकं प्रातिपदिकार्था लिंगान्तर्गता भवति तद तस्मिन्नेव पक्षे अस्माकं स्त्रियां इति सूत्रे भाष्यकारेण यद स्त्रीत्वे द्योति इति यो अर्थः कृतः तस्य अर्थस्यापि अस्माकं संगति भवति तस्मात् स्त्रीत्वमपि अस्माकं प्रातिपदिकार्थान्तर्गतम् इति भाष्य प्रामाण्यता गच्छति पुंस्तमपि अत्रैव लिखितं तस्मात् छतो न पुंसि इति पुंसि इत्यस्य पुंस शब्दस्य प्रकृतित्वे इत्यर्थः पुंसि वर्तमानात् प्रातिपदिकात् इत्यादिकं तदर्थः कर्तव्यः तस्मात् अस्माकम् आगच्छति प्रातिपदिकार्थः लिंगमपि वर्तते तथापि अस्मिन् सूत्रे लिंगग्रहण सामर्थ्यात् अस्माकं सः अर्थः अत्र न ग्राह्यः अपि तु कश्चन विलक्षणः पारिभाषिकः अर्थग्राह्यः स च अर्थः कः तर्हि नियतो तत्र प्रवृत्तिनिमित्तदाश्रयः अयम् अर्थः प्रातिपदिकार्थपदेन ग्राह्यः न तु प्रातिपदिकनिषक्तिविषयीभूतो अर्थः अत्र न ग्राह्यः अपि तु संकुचितः अर्थग्राह्यः इति अस्माकम् आचार्य नागेशः इति रीत्या प्रातिपदिकार्थपदेन प्रवृत्तिनिमित्तदाश्रय अस्मिन् सूत्रे अन्यत् तत्र प्रातिपदिकार्थपदेन लिंगस्यापि ग्रहणं भवति तेन समोर नपुंसकात् ह्रस्वो नपुंसके प्रातिपदिकस्य तस्मात् छतो न पुंसि स्त्रियां इति सूत्रा भाष्यस्य संगतिरपि भवति लिंगग्रहण सामर्थ्यात् ते अत्र अर्थः न ग्राह्या इति भगवता पाणिनि इति सूत्रे अस्मिन् सूत्रे लिंगग्रहण सामर्थ्यात् प्रातिपदिकारपदेन अयमर्थः न ग्राह्यः तस्यापि अत्र लिंगग्रहणस्यापि अत्र इदानीम् एतादृश अर्थ स्वीक्रियमाणे तस्यापि सार्थकता भवति इति वयं प्रातिपदिकारपदेन कार्थः श्रीमतां नागोजिभट्टानाम् अभिप्रेतः तथा च प्रवृत्तिनिमित्त तस्य शब्दस्य को अर्थः तस्य कथं समन्वयः इति अस्माभिः प्रतिपादितम् इतोपि अनेके पक्षाः अस्माकं शास्त्रेषु निरूपिताः सन्ति यथावसरं वयं वक्ष्यामः इत्युक्त्वा अहं विरमामि।